अथ द्वितीयोऽध्यायः। ध्यानं शृणु महादेवी सर्वानन्दप्रदायकम् सर्वसौख्यकरं चैव भुक्तिमुक्तिप्रदायकम्। श्रीमत्परं ब्रह्म गुरुं स्मरामि, श्रीमत्परं ब्रह्म गुरुं भजामि, श्रीमत्परं ब्रह्म गुरुं वदामि, श्रीमत्परं ब्रह्म गुरुं नमामि। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। हृदम्बुजे कर्णिकमध्यसंस्थे सिंहासने संस्थित दिव्यमूर्तिं ध्यायेद्गुरुं चन्द्रकलाप्रकाशं सच्चित्सुखाभीष्टवरं ददानम्। श्वेताम्बरश्वेतविलेपपुष्पं मुक्ताविभूषं मुदितं द्विनेत्रं वामाङ्कपीठस्थितदिव्यशक्तिं मन्दस्मितं पूर्णकृपानिधानम्। आनन्दमानन्दकरं प्रसन्नं ज्ञानस्वरूपं निजबोधयुक्तं योगीन्द्रमीड्यं भवरोगवैद्यं श्रीमद्गुरुं नित्यमहं नमामि। वन्दे गुरूणां चरणारविन्दे सन्दर्शितस्वात्मसुखावबोधे जनस्य ये जाङ्गलिकायमाने संसारहालाहलमोहशान्त्यैः। यस्मिन् सृष्टिस्थितिध्वंसा निग्रहानुग्रहात्मकम् कृत्यं पञ्चविधं शश्वत् भासते तं गुरुं भजेत्। पादाब्जे सर्वसंसारा दावकालानलं स्वके ब्रह्मरन्ध्रे स्थितां भोजा मध्यस्थं चन्द्रमण्डलम्। अकधादित्रिरेखाब्जे सहस्रदलमण्डले हंसपार्श्वत्रिकोणे च स्मरेत् तन्मध्यगं गुरुं। नित्यं शुद्धं निराभासं निराकारं निरञ्जनं नित्यबोधं चिदानन्दं गुरुं ब्रह्म नमाम्यहम्। सकलभुवनसृष्टिः कल्पिता शेषसृष्टिः निखिलनिगमदृष्टिः सत्पदार्थैकसृष्टिः अतद्गणपरमेष्टिः सत्पदार्थैकदृष्टिः भवगुणपरमेष्टिः मोक्षमार्गैकदृष्टिः। सकलभुवनरङ्गा स्थापना स्तम्भयष्टिः सकरुणरसवृष्टिः तत्त्वमाला समष्टिः। सकलसमयसृष्टिः सच्चिदानन्ददृष्टिः निवसतु मयि नित्यं श्रीगुरोर्दिव्यदृष्टिः। न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं न गुरोरधिकं। शिवशासनतः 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 शिवशासनतः। इदमेव शिवम् इदमेव शिवम् इदमेव शिवम् इदमेव शिवम्। हरिशासनतो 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 हरिशासनतः। विदितं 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 विजनं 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 विजनं। विधिशासनतो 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 विधिशासनतः। एवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं तदा गुरूपदेशेन
मुक्तोऽहमिति भावयेत् गुरूपदिष्टमार्गेण मनः शुद्धिं तु कारयत् अनित्यं खण्डयेत् सर्वं यत्किञ्चिच्चात्मगोचरम् ज्ञेयं सर्वं प्रतीतं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं कुर्यात् नान्यः पन्था द्वितीयकः किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्तिः विना गुरुकृपां परां करुणा खड्गपातेन छित्त्वा पाशाष्टकं शिशोः सम्यगानन्दजनकः सद्गुरुः सोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दा करोति यः स याति नरकान् घोरान् यावच्चन्द्रदिवाकरौ यावत् कल्पान्तको देहः तावद्देवि गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञशिष्यैः कदाचन गुरोरग्रेण वक्तव्यम् असत्यं तु कदाचन गुरुं त्वं कृत्य हुङ्कृत्य गुरुसान्निध्य भाषणः अरण्ये निर्जले देशे सम्भवेत् ब्रह्म राक्षसः अद्वैतं भावयेत् नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यात् अद्वैतं गुरुसन्निधौ दृश्यविस्मृतिपर्यन्तं कुर्यात् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्व्यतिरेकिणः अपि सम्पूर्णतत्त्वज्ञः गुरुत्यागी भवेद्यदा भवत्येव हितस्यान्ता काले विक्षेपमुत्कटम् गुरुकार्यं न लङ्घेता नापृष्ट्या कार्यमाचरेत् न ह्युत्तिष्ठेद्दिशे नत्वा गुरुसद्भावशोभितः गुरौ सति स्वयं देवी परेशन्तु कदाचन उपदेशं न कुर्याथि तदा चेत्राक्षसो भवेत् न गुरोराश्रमे कुर्यात् दुष्पानं परिसर्पणम् दीक्षा व्याख्या प्रभुत्वादि गुरोराज्ञां न कारयेत् नोपाश्रयं च पर्यङ्कं न च पादप्रसारणम् नाङ्गभोगादिकं कुर्यात् न लीलामपरामपि गुरूणां सदसद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञां दिवा रात्रौ दासवत् विवसेद् गुरौ अदत्तं न गुरोर्द्रव्यम् उपभुञ्जीत कर्हिचित् दत्तं च रङ्कवद्ग्राह्यं प्राणोऽप्येतेन लभ्यते पादुकासनशय्यादि गुरुणा यदभीष्टितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुच्छायां न लङ्घयेत् नोल्बणं धारयेद्वेषं नालङ्कारं स्ततोल्बणान् गुरुनिन्दाकरं दृष्ट्या धावयेदधभासयेत् स्थानं वा तत्परित्याज्यं जिह्वाच्छेदाक्षमो यदि नोच्छिष्टं कस्यचिद्देयं गुरोराज्ञां न च त्यजेत् कृत्स्नमुच्छिष्टमादाय हविरिव भक्षयेत् स्वयं नानृतं नाप्रियं चैव न गर्वं नापि वा बहु न नियोगपरं ब्रूयाद्
गुरोराज्ञां विभावयेत् प्रभो देवकुलेशानां स्वामिन् राजन् कुलेश्वर इति सम्बोधनैर्भीतः गुरुभावेन सर्वदा मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुः सन्त्राति पार्वती अशक्ता हि सुराद्याश्च ह्यशक्ता मुनयस्तथा गुरुशापोपपन्नस्य रक्षणाय च कुत्रचित् मन्त्रराजमिमं देवी गुरुरित्यक्षरद्वयम् स्मृतिवेदपुराणानां सारमेव न संशयः सत्कारमानपूजार्थं दण्डकाशाय धारणः ससन्न्यासी न वक्तव्या सन्न्यासी ज्ञानतत्परः विजानन्ति महावाक्यं गुरोच्चरणसेवया तेनै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत्परं भासयन् ब्रह्म भावञ्च दीपो दीपान्तरं यथा गुरुप्रसादतः स्वात्मनि आत्मारामनिरीक्षणात् समता मुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते आब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकम् स्थावरं जङ्गमं चैव प्रणमामि जगन्मयम् वन्देऽहं सच्चिदानन्दं भावातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात्परतरं ध्यायेत् नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदाकारम् आनन्दं सोऽहमित्युत अंगुष्ठमात्रं पुरुष ध्यायेच्च चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते अजोऽहममरोऽहं च अनादिनिधनो ह्यहम् अविकारश्चिदानन्दः अणीयान्महतो महान् अपूर्वमपरं नित्यं स्वयं ज्योतिर्निरामयम् विरजं परमाकाशं ध्रुवमानन्दमव्ययम् अगोचरं तथा गम्यं नामरूपविवर्जितम् निःशब्दं तु विजानीयात् स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णत्वस्वभावत्वं तथा ब्रह्मणि शाश्वतम् यथा निजस्वभावेन कुण्डले कटकादयः सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतम् स्वयं तथा विधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानाद् यथा भवति तादृशः गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत् पिण्डे पदे तथा रूपे मुक्तास्ते नात्र संशयः पार्वत्युवाच पिण्डं किन्तु महादेव पदं किं समुदाहृतं रूपातीतं च रूपं किं एतदाख्याहि शङ्कर श्रीमहादेव उवाच पिण्डं कुण्डलिनी शक्तिः पदं हंसमुदाहृतं रूपं बिन्दुरिति ज्ञेयं
रूपतीतं निरञ्जनम् पिण्डे मुक्ता पदे मुक्ताः रूपे मुक्ता वरानने रूपातीते तु ये मुक्ताः ते मुक्ताक्नात्र संशयः गुरुध्यानेनैव नित्यम् देही ब्रह्ममयो भवेत् स्थितश्च यत्र कुत्रापि मुक्तोऽसौ नात्र संशयः ज्ञानं वैराग्यमैश्वर्यं यशश्री स्वमुदाहृतम् षड्गुणैश्वर्ययुक्तो हि भगवान् श्रो गुरुप्रिये गुरुः शिवो गुरुर्देवो गुरुर्बन्धुः शरीरिणाम् गुरुरात्मा गुरुर्जीवो गुरोरन्यन्न विद्यते एकाकी निःस्पृहः शान्तः चिन्तासूया विवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रतन्त्रके गुरोप्रसादादन्यत्र सुख नास्ति महीतले चार्वाक वैष्णवमते सुखं प्राभाकरे नहि गुरोपादान्तिके यद्वत् सुखं वेदान्तसम्मतम् न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनाम् यत्सुखं वीतरागस्य मुनेरेकान्तवासिनः नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि इन्द्रं च मन्यते रङ्कं नृपाणां तत्र का कथा यतः परमकैवल्यं गुरुमार्गेण वै भवेत् गुरुभक्तिरतः कार्या सर्वदा मोक्षकाङ्क्षिभिः एकमेवाद्वितीयोऽहं गुरुवाक्येन निश्चितः एवमभ्यस्यता नित्यं न सेव्यं वै वनान्तरम् अभ्यासान्निमिषेणैव समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति किमावाहनमव्यक्ते व्यापके किं विसर्जनम् आमूर्ते च कथं पूजा कथं ध्यानं निरामये गुरुर्विष्णुः सत्त्वमयो राजसच्चतुराननः तामसो रुद्ररूपेण सृजत्यवतिहन्ति च स्वयं ब्रह्ममयो भूत्वा तत्परं चावलोकयेत् परात्परतरं नान्यत् सर्वगं तन्निरामयम् तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निःस्पृहः शान्तः स्थातव्यं तत्प्रसादतः लब्धं वा धनलब्धं वा स्वल्पं वा बहुलं तथा निष्कामेनैव भोक्तव्यं सदा सन्तुष्टमानसः सर्वज्ञपदमित्याहुः देही सर्वमयो भुवि सदानन्दः सदा शान्तः रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजनः मुक्तस्य लक्षणं देवी तवाग्रे कथितं मया उपदेशस्वयं देवी गुरुमार्गेण मुक्तिदः गुरुभक्तिस्तथात्यन्ता कर्तव्या वै मनीषिणः नित्ययुक्ताश्रयः सर्वा वेदकृत् सर्ववेदकृत् स्वपरज्ञानदाता च तं वन्दे गुरुमीश्वरम् यद्यप्यधीता निगमाः षडङ्गा आगमाप्रिये अध्यात्मादीनि शास्त्राणि
ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतोऽथवा गुरुतत्त्वविहीनश्चेत् तत्सर्वं व्यर्थमेव हि शिवस्वरूपमज्ञात्वा शिवपूजा कृता यदि सा पूजा नाम मात्रं स्यात् चित्रदीप इव प्रिये सर्वं स्यात् सफलं कर्म गुरुदीक्षा प्रभावतः गुरुलाभात् सर्वलाभः गुरुहीनस्तु बालिशः गुरुहीनः पशुः कीटः पतंगो वक्तुमर्हति शिवरूपं स्वरूपं च न जानाति यतः स्वयं तस्मात् सर्वप्रयत्नेन सर्वसंगविवर्जितः विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् निरस्त सर्वसन्देह एकीकृत्य सुदर्शनम् रहस्यं यो दर्शयति भजामि गुरुमीश्वरम् ज्ञानहीनो गुरुस्ताज्यो मिथ्यावादी विडम्बकः स्वविश्रान्तिं न जानाति परशान्तिं करोति किम् शिलाय किं परं ज्ञानं शिलासङ्घप्रतारणे स्वयं तर्तुं न जानाति परं निस्तारयेत् कथम् न वन्दनीयास्ते कष्टं दर्शनात् भ्रान्तिकारकाः वर्जयेत्तान् गुरून् दूरे धीरस्य तु समाश्रयेत् पाषण्डिनः पापरताः नास्तिका भेदबुद्धयः स्त्रीलम्पटा दुराचारा कृतघ्ना बकवृत्तयः कर्मभ्रष्टा क्षमानष्टा निन्द्यतर्कैश्च वादिनः कामिनः क्रोधिनश्चैव हिंस्राश्चण्डाश्शठास्तथा ज्ञानलुप्त्वा न कर्तव्या महापापास्तथा प्रिये येभ्यो भिन्नो गुरुः सेव्या एकभक्त्या विचार्य च शिष्यादन्यत्र देवेशी न वदेद्यस्य कस्यचित् नराणां च फलप्राप्तौ भक्तिरेव हि कारणम् गूढो दृढश्च प्रीतश्च मौनेन समाहितः सकृत्कामगतो वापि पञ्चधा गुरुरीरितः सर्वं गुरुमुखाल्लब्धं सफलं पापनाशनं यद्यदात्महितं वस्तु तत्तद्द्रव्यं न वञ्चयेत् गुरुदेवार्पणं वस्तु तेन तुष्टोऽस्मि सुव्रते श्रीगुरो पादुकां मुद्रां मूलमन्त्रं च गोपयेत् नतास्मि तेनाधपदारविन्दं बुद्धीन्द्रियप्राणमनोवचोभिः यच्चिन्त्यते भावितमात्मयुक्तौ मुमुक्षुभिः कर्ममयोपशान्तये अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकं देवी लौकिकं तु विवर्जयेत् लौकिका धर्मतो याति ज्ञानहीनो भवार्णवे ज्ञानभावे च यत्सर्वं कर्म निष्कर्म श्यामति इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत्प्रदानेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतैर्दुःखैः सर्वदा प्रजपेन्मुदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति
गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहरा चैव सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वा विभूते सिद्धिदा भवेत् अथवा मोहने वस्ये स्वयमेव जपेत् सदा कुशदूर्वासने देवी ह्यासने शुभ्रकम्बळे उपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वस्ये रक्तासनं प्रिये पद्मासने जपेन्नित्यं शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलम् कृष्णाजिने ज्ञानसिद्धिः मोक्षश्रीर्व्याघ्रचर्माणि कुशासने ज्ञानसिद्धिः सर्वसिद्धिस्तु कम्बळे आग्नेयां कर्षणं चैव वायुव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च उदज्मुखः शान्तिजाप्ये वस्ये पूर्वमुखस्तथा याम्येतु मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवराजप्रियकरं राजानं वशमानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्म सिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहम् दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम् मोहशान्तिकरं चैव बन्धमोक्षकरं परम् स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयम् नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहम् सर्वशान्तिकरं नित्यम् इदं वन्ध्यासुपुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रविवर्धनम् निष्कामजापि विधवा पठेन्मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते चान्यजन्मनि सर्वदुःखमयं विघ्नं नाशयेत्तापहारकम् सर्वपापप्रशमनं धर्मकामार्थमोक्षदम् यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् काम्यानां कामधेनुर्वै कल्पते कल्पपादपः चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकम् लिखित्वा पूजयेत्यस्तु मोक्षश्रियम् अवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ताः सौराश्च गाणापत्याश्च वैष्णवाः शैवाः पाशुपताः सर्वे सत्यं सत्यं न संशयः ॐ तत्सत् इति श्रीस्कान्दपुराणे उत्तरखण्डे उमामहेश्वर संवादे श्रीगुरुगीतायां द्वितीयोऽध्यायः।